श्रीमन्नारायणीयं दशकं 4 योगा एंड इट्स अटेनमेंट। कल्यतां मम कुरुष्वतावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पंकजात्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य संततं प्राणवायुमभियम्य निर्मलाः। इन्द्रियाणि विषयादतापहृत्यास्महे भवदुपासनोन्मुखाः। अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रतां उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता हृतात्मनाम्। सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक। आश्रिताः पुनरतः परिच्युता वारभे महि च धारणादिकम्। इत्तमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः। मुक्तभक् कुलमौलितां गता संचरेम शुकनारदादिवत्। त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा। योगवश्यमनिलं षडाश्रयैरुन्नयत् यजसुषुम्नयाशनैः। लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः। ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते। अग्निवासरवलर्क्षपक्षगैर्वुत्तरायणजुषा च दैवतैः। प्रापितो रविपदं भवत्
परो मोदवान् ध्रुवपदान्तमीयते। आस्थितोऽथ महरालये यदा शेषवक्त्रदः नोष्मणाद्यते। ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा। तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रलय एति मुक्तताम्। स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा। तस्य चक्षितिपयो महो निलद्यो महत् प्रकृति सप्तकावृतिः। तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो। अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते। सच्चिदात्मकभवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम्। ॐ श्रीकृष्णाय परब्रह्मणे नमः।